पञ्चदशोऽध्यायः अथ पञ्चदशोऽध्यायः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः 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 श्रीभगवानुवाच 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 ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् ऊर्ध्वमूलमधः शाखम् अश्वत्थम् प्राहुरव्ययम् अश्वत्थम् प्राहुरव्ययम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य छन्दांसि यस्य छन्दांसि यस्य पर्णानि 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 यस्तं वेद यस्तं वेद यस्तं वेद स वेदवित् स वेदवित् स वेदवित् श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् Sri Bhagavan Krishna says, the imperishable banyan tree of life, symbolized by the Ashwattha, has its roots above, with the leaves and branches spreading below the earth. The leaves are said to be the Vedic hymns. One who knows this eternal tree becomes the knower of the Vedas.